भक्तामर स्तोत्रम आचार्य श्री मानतुंग स्वामी। भक्तामर प्रणत मौलिमणि प्रभाणा बोध्योतकं दलित पाप तमो वितानम सम्यक् प्रणम्य जिन पादयुगं युगादा वालंबनं भवजले पततां जनानां यः संस्तुतः सकल वाङ्मय तत्त्वबोधा दुद्भूत बुद्धि पटुभि सुरलोकनाथै स्तोत्रैर्जगत्रितय चित्त हरैरुदारै स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रम् बुद्ध्या विनापि विबुधार्चित पादपीठ स्तोतुं समुद्यतमतिर्विगतत्रपोहम् बालं विहाय जल संस्थितमिन्दुबिम्ब मन्यः क इच्छति जन सहसा ग्रहीतुं वक्तुं गुणान् गुण समुद्र शशांक कांतान् कस्ते क्षमः सुरगुरु प्रतिमोऽपि बोध्या कल्पांत काल पवनोद्धत नाक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगत शक्तिरपि प्रवृत्तः प्रीत्यात्मवीर्यमविचार्य मृगी मृगेन्द्रम् नाभेति किं निज शिशो परिपालनार्थम् अल्पश्रुतं श्रुतवतां परिहास धाम त्वद्भक्तिरेव मुखरी कुरुते बलान्मां यत्कोकिलः किल मधौ मधुरं विरौति तच्चामृचारुकलिका निकरैकहेतुः त्वत्संस्तवेन भवसन्तति सन्निबद्धं पापं क्षणाशयमुपैति शरीरभाजाम् आक्रान्तलोकमलिनीलमशेषमाशु सूर्यांशु भिन्नमिव शार्वरमन्धकारम् मत्वेति नाथ तव संस्तवनं नयेद मारभ्यते तनुधियापि तव प्रभावात् चेतो हरिष्यति सतां नलिनीदलेषु मुक्ता फलद्युतिमुपैति ननूदबिन्दुः आस्तां तव स्तवनमस्तसमस्तदोषं त्वत्सङ्कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी नात्यद्भुतं भुवन भूषण भूतनाथ भूतैर्गुणैर्भुवि भवन्तमभीष्टुवन्तः तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं य इह नात्मसमं करोति दृष्ट्वा भवन्तमनिमेष विलोकनीयं नान्यत्र तोषमुपयाति जनस्य चक्षुः पीत्वा पयः शशिकर द्युतिदुग्ध सिन्धो शारं जलं जलनिधेरसि तुं क इच्छेत् यै शान्तरागरुचिभिः परमाणुभेस्त्वं निर्मापितस्त्रिभुवनैकललामभूत तावन्त एव खलु ते प्यणवः पृथिव्यां यत्ते समानमपरं न हि रूपमस्ति वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं फणिशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् सम्पूर्णमण्डल शशाङ्ककलाकलाप शुभ्रा गुणास्त्रिभुवनं तव लङ्घयन्ति ये संश्रितास्त्रिजगदीश्वरनाथमेकं कस्तान्निवारयति सञ्चरतो यथेष्टं चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिर्नीतं मनागपि मनो न विकारमार्गम् कल्पान्तकालमरुता चलिताचलेन किं मन्दराद्रिशिखरं चलितं कदाचित् निर्धूमवर्तिरपवर्जित तैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि गम्यो न जातु मरुतां चलिताचलानां दीपो परस्त्वमसि नाथ जगत्प्रकाशः नास्तं कदाचिदुपयासि न राहुगम्यः स्पष्टीकरोऽसि सहसा युगपजगन्ती नाम्भो धरोदर निरुद्ध महाप्रभावः सूर्यातिशायि महिमासि मुनीन्द्रलोके नित्योदयं दलितमोहमहान्धकारं गम्यं न राहुवदनस्य न वारिदानां विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतय जगदपूर्वशशाङ्कबिम्बम् किं शर्वरीषु शशिनानि विवस्वता वा युष्मन्मुखेन्दुदलितेषु तमस्सु नाथ निष्पन्नशालिवनशालिनि जीवलोके कार्यं कियज्जलधरैर्जलभारनम्रैः ज्ञानं यथा त्वयि विभाति कृतावकाशं नैवं तथा हरिहरादिषु नायकेषु
तेजस्फुरन्मणिषु याति यथा महत्वम् नैवं तु काच शकले किरणाकुलेऽपि मन्ये वरं हरिहरादय एव दृष्टा दृष्टेषु येषु हृदयं त्वयि तोषमेति किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनोहरति नाथ भवान्तरेऽपि स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्या सुतं त्वदुपमं जननी प्रसूता सर्वा दिशो दधति भानि सहस्ररश्मिं प्राचेव दिग्जनयति स्फुरदंशु जालम् त्वामात्मनन्ति मुनयः परमं पुमांस मादित्यवर्णममलं तमसः पुरस्तात् त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्यः शिवः शिवपदस्य मुनीन्द्रपन्थाः त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माणमीश्वरमनन्तमनङ्गकेतुं योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्तः बुद्धस्त्वमेव विबुधार्चित बुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रय शङ्करत्वात् धातासि धीर शिव मार्गविधिर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि तुभ्यं नमस्ति भुवनातिहराय नाथ तुभ्यं नमः क्षितितलामलभूषणाय तुभ्यं नमस्ति जगतः परमेश्वराय तुभ्यं नमो जिन भवो दधिशोषणाय को विस्मयोऽत्र यदि नाम गुणैरशेषैस्त्वं संश्रितो निरवकाशतया मुनीश दोषैरुपात विविधाश्रय जात गर्वैः स्वपनान्तरेऽपि न कदाचिदपीक्षितोऽसि उच्चैरशोकतरु संश्रितमुनमयूख मा भाति रूपममलं भवतो नितान्तं स्पष्टोल्लसत्किरणमस्ततमो वितानं बिम्बं रवेरिव पयोधरपार्श्ववर्ती सिंहासने मणिमयूखशिखा विचित्रे विभ्राजते तव वपुः कनकावदातं बिम्बं वियद्विलसदंशुलता वितानं तुङ्गो दयाद्रिशिरसीव सहस्ररश्मेः कुन्दावदात् चलचामरचारुशोभम् विभ्राजते तव वपुः कलधौतकान्तम् उद्यच्छशाङ्कशुचिनिर्झर्वारिधार वोचैस्तटं सुरगिरे रिवशात् कौम्भम् छत्रत्रयं तव विभाति शशाङ्ककान्त मुच्चैस्थितं स्थगित भानुकरप्रतापम् मुक्ता फलप्रकरजालविवृद्धशोभम् प्रख्यापयति जगतः परमेश्वरत्वम् गम्भीरतारिरवपूरित दिग्विभाग त्रैलोक्यलोकशुभसङ्गमभूतिदक्षः सद्धर्मराज जय घोषण घोषकः सन् खेदुन्दुभिर्ध्वनति ते यशसः प्रवादी मन्दार सुन्दर न मेरु सुपारि जात सन्तानकादिकुसुमोत्कर्वृष्टिरुद्धा गन्धोदबिन्दुशुभ मन्द मरुत्प्रयाता दिव्या दिवः पतति ते वचसां ततिर्वा शुम्भत्प्रभावलय भूरि विभावि भोस्ते लोकत्रये द्युतिमतां द्युतिमाक्षिपन्ति रोद्यद्दिवाकर निरन्तर्भूरि सङ्ख्या दीप्या जयत्यपि निशामपि सोम सौम्या स्वर्गापवर्गगममार्ग विमार्गणेष्टः स धर्मतत्त्वकथनैकपटुस्त्रिलोक्याः दिव्य ध्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभाव परिणाम गुणैः प्रयोज्यः उन्निद्र हेमनव पंकज पुंज कांति पर्युल्लसन्नख मयूख शिखाभिरामौ पादौ पदानि तव यत्र जिनेन्द्र धरतः पद्मानि तत्र विबुधा परिकल्पयन्ति इत्थं यथा तव विभूतिर्भू जिनेन्द्र धर्मोपदेशन विधौ न तथा परस्य यादृक्प्रभादिन कृतः प्रहतान्धकारा तादृक् कुतो ग्रहगणस्य विकाशिनोऽपि स्योतन्मदा विलविलोलकपोलमूल मत भ्रमद भ्रमर नाद विवृद्धकोपम् ऐरावताभमिभमोद्धतमापतन्तम् दृष्ट्वा भयं भवति नो भवदाश्रितानां भिन्नेव कुम्भगलदुज्ज्वलशोणिताक मुक्ता फल प्रकर भूषित भूमि भागः बद्ध क्रमः क्रमगतं हरिणाधिपोऽपि
नाक्रामते क्रमयुगाचल संश्रितं ते कल्पांत काल पवनोधत वन्निकल्पम् दावानलं ज्वलितमुज्ज्वलमुस्फुलिंगम् विश्वं जिघसुमिव सम्मुखमापतन्तम् त्वन्नाम कीर्तन जलं शमयत्यशेषम् रक्तेक्षणं समदकोकिलकण्ठनीलम् क्रोधोद्धतं फणिनमुत्फणमापतन्तम् आक्रामति क्रमयुगेण निरस्तशङ्कस्त्वन्नाम नागदमनी हृदयस्य पुंसः वल्गत्तुरंग गज गर्जित भीमनाद माजौ बलं बलवतामपि भूपतीनां उद्यद्दिवाकरमयूख शिखापवेधं त्वत्कीर्तनातम इवाशुभिदामुपैति कुन्ताग्र भिन्न गज शोणित वारिवाह वेगावतार तरणातुर योध भीमे युद्धे जयं विजित दुर्जय जेय पक्षास् त्वत्पाद पंकज वनाश्रयणो लभन्ते अम्भो निधौ शोभित भीषण नकृचक् पाठीन पीठ भय दोल्वण वाड वाग्नौ रंगत्तरंग शिखर स्थित यान पातास् त्रासं विहाय भवतः स्मरणाद् व्रजन्ति उद्भूत भीषण जलोदर भार भुगना सोच्यां दशामुपगताश्युत जीविताशा त्वत्पाद पंकज रजोमृत दिग्ध देहा मर्त्या भवन्ति मकर ध्वज तुल्य रूपा आपाद कंठ मुरु श्रृंखल वेष्टितांगा गाढ़ं बृहन्नि गढ़ कोटि निघृष्ट जंघा त्वन्नाम मंत्र मनिशं मनुजा स्मरन्तः सद्यः स्वयं विगत बंध भया भवन्ति मत्तद्विपेन्द्र मृगराज दवान लाही संग्राम वारिधि महोदर बंधनोथम् अस्याशु नाशमुपयाति भयं धियेव यस्तावकं स्तवमिमं मतिमानधीते स्तोतस्रजं तव जिनेन्द्र गुणैर्निबद्धां भक्त्या मया रुचिर वर्ण विचित्र पुष्पां धत्ति जनोय इह कंठ गता मजसं तम्मानतुंगमवशा समुपैति लक्ष्मी इति श्रीमानतुंगाचार्य विरचितं आदिनाथ स्तोत्रं समाप्तम्।